अथ माहेश्वर कवचम्। ॐ नमो भगवते रुद्राय। राजोवाच। अङ्गन्यासं यदुक्तं भो महेशाक्षरसंयुतं विधानं कीदृशं तस्य कर्तव्यं केन हेतुना तद्वदस्व महाभाग विस्तरेण ममाग्रतः। भृगुरुवाच। कवचं माहेश्वरं राजन् देवैरपि सुदुर्लभं यः करोति स्वगात्रेषु पूतात्मा सम्भवेन्नरः। कृत्वा न्यासमिमं यस्तु सङ्ग्रामप्रविशेन्नरः न सरास्तो मरास्तस्य खड्गशक्तिपरस्वधाः प्रभवन्ति रिपोः क्वापि भवेच्छिवपराक्रमः। व्याधिग्रस्तस्तु यः कश्चित् कारयेच्चैव मार्जनम् एकादशकुशैः साग्रैर्मुक्तो भवति नान्यथा। न भूता न पिशाचाश्च कूष्माण्डा न विनायकाः शिवस्मरणमात्रेण न विसन्ति कलेवरे। ॐ नमः पञ्चवक्त्राय शशिसोमार्कनेत्राय भयार्तानामभयाय मम सर्वगात्ररक्षार्थे विनियोगः। ॐ ह्रौं ह्रां ह्रं मन्त्रेणानेन वृषगोमयभस्मस्नानम् आमन्त्र्य ललाटे तिलकमादाय पठेत्। त्राहि मां देव दुष्प्रेक्ष्य शत्रूणां भयवर्धन। ॐ स्वच्छन्दभैरवः प्राच्याम् आग्नेयां शिखिलोचनः भूतेशो दक्षिणे भागे नैऋत्यां भीमदर्शनः वारुणे वृषकेतुश्च वायौ रक्षतु शङ्करः। दिग्वासाः सौम्यतो नित्य मैशान्यां मदनान्तकः। वामदेव ऊर्ध्वतो रक्षेत् अधो रक्षेत् त्रिलोचनः। पुरारिः पुरतः पातु कपर्दी पातु पृष्ठतः। विश्वेशो दक्षिणे भागे वामे कालीपतिः सदा। माहेश्वरः शिरोभागे भवो भाले सदावतु। भ्रुवोर्मध्ये महातेजास् त्रिनेत्रो नेत्रयोर्द्वयोः पिनाकी नासिकादेशे कर्णयोर्गिरिजापतिः। उग्रः कपोलतो रक्षेन् मुखदेशे महाभुजः। जिह्वायामन्धकध्वंसी दन्तान् रक्षतु मृत्युजित्। नीलकण्ठः सदा कण्ठे पृष्ठे कामाङ्गनासनः। त्रिपुरारिः स्कन्धदेशे बाहवोश्च चन्द्रशेखरः। हस्तिचर्मधरो हस्ते नखाङ्गुलिषु शूलभृत्। भवानी सह पातु हृदयं पातु दरकटिर्मृडः। गुदे लिङ्गे च मेढ्रे च नाभौ च प्रमथाधिपः। जङ्घोरुचरणे भीमः सर्वाङ्गे केशवप्रियः। रोमकूपे विरूपाक्षः शब्दे स्पर्शे च योगविक्। रक्तमज्जावसामास शुक्रे वसुगणार्चितः। प्राणापानसमानेषु दानव्यानेषु धूर्जटिः। रक्षाहीनं तु यतस्थानं वर्जितं कवचेन यत्। तत्सर्वं रक्ष मे देवा व्याधिर्दुर्गज्वरादितः। कार्यं कर्म त्विदं प्राज्ञैर्दीपं प्रज्वाल्य सर्पिषा। निवेद्य शिखिनेत्राय। वारयेच्चोत्तरं मुखं। ज्वरदाह परिक्रान्तं तथान्यव्याधिसंयुतं कुशैः सम्मार्ज्य सम्मार्ज्य क्षिपेदीप्सिखे ज्वरम्। ऐकाहिकं द्व्याहिकं वा तृतीयकचतुर्थकं वातपित्तकफोद्भूतं सन्निपातोग्रतेजसम्। अन्यद्दुःखदुराधर्षं कर्म चाभिचारिकं धातुस्थं कफसम्मिश्रं विषमकामसम्भवं भूताभिसङ्गसङ्गर्तं भूतचेष्टादिसंस्थितं शिवाज्ञां घोरमन्त्रेण पूर्ववृत्तं स्वयं स्मर। जहि देहं मनुष्यस्थ दीपं गच्छ महाज्वर कृत्वा तु कवचं दिव्यं सर्वव्याधिभयार्दनं न बाधन्ते व्याधयस्तं बालग्रहभयाश्च ये। लूताविस्फोटकं घोर शिरोर्तिक्षर्दिविग्रहं कामलाक्षयकासञ्च गुल्मस्मरीभगन्धरान् शूलोन्मादञ्च हृद्रोगं यकृतं पाण्डुविद्रधिम्। अतिसारादयो रोगा डाकनिग्रहपीडितां पामाविचर्चिकाद्रु कुष्ठव्याधिविसार्दनं स्मरणान्नाशयत्यासु कवचं शूलपाणिनः। यस्तु स्मरति नित्यं वै यस्तु धारयते नरः समुक्तः सर्वपापेभ्यो वसेच्छिवपुरे चिरं। शक्यव्रतस्य दानस्य यज्ञस्यास्तीव शास्त्रतः न संख्या विद्यते शम्भोः सर्वकामफलप्रदं। श्रोतव्यं सततं भक्त्या कवचं सर्वकामिकं लिखितं तिष्ठते यस्य गृहे सम्यगनुत्तमं। न तत्र कलहोद्वेगं न कालमरणं भवेत् नाल्पप्रजाः स्त्रियस्तत्र न दौर्भाग्यसमाश्रिताः। तस्मान्माहेश्वरं नाम कवचं सुरगणार्चितं श्रोतव्यं पठितव्यं च मन्तव्यं भावुकप्रदं। माहेश्वरस्य कवचं सर्वव्याधिनिषूदनं यः पठेच्चेन्नरो नित्यं स व्रजेच्छाङ्करं पुरम्। ॐ नमो भगवते रुद्राय। राजोवाच अङ्गन्यासं यदुक्तं भो महेशाक्षरसंयुतं विधानं कीदृशं तस्य कर्तव्यं केन हेतुना तद्वदस्व महाभाग विस्तरेण ममाग्रतः। भृगुरुवाच कवचं माहेश्वरं राजन् देवैरपि सुदुर्लभं यः करोति स्वगात्रेषु पूतात्मा सम्भवेन्नरः। कृत्वा न्यासमिमं यस्तु सङ्ग्रामप्रविशेन्नरः न सरास्तोमरास्तस्य खड्गशक्तिपरस्वधाः प्रभवन्ति रिपोः क्वापि भवेच्छिवपराक्रमः। व्याधिग्रस्तस्तु यः कश्चित् कारयेच्चैव मार्जनम् एकादशकुशैः साग्रैर्मुक्तो भवति नान्यथा। न भूता न पिशाचाश्च कूष्माण्डा न विनायकाः शिवस्मरणमात्रेण न विसन्ति कलेवरे। ॐ नमः पञ्चवक्त्राय शशिसोमार्कनेत्राय भयार्तानामभयाय मम सर्वगात्ररक्षार्थे विनियोगः। ॐ ह्रौं ह्रां ह्रं मन्त्रेणानेन वृषगोमयभस्मस्नानम् आमन्त्र्य ललाटे तिलकमादाय पठेत्। त्राहि मां देव दुष्प्रेक्ष्य शत्रूणां भयवर्धन। ॐ स्वच्छन्दभैरवः प्राच्याम् आग्नेयां शिखिलोचनः भूतेशो दक्षिणे भागे नैऋत्यां भीमदर्शनः वारुणे वृषकेतुश्च वायौ रक्षतु शङ्करः। दिग्वासाः सौम्यतो नित्य मैशान्यां मदनान्तकः। वामदेव ऊर्ध्वतो रक्षेत् अधो रक्षेत् त्रिलोचनः। पुरारिः पुरतः पातु कपर्दी पातु पृष्ठतः। विश्वेशो दक्षिणे भागे वामे कालीपतिः सदा। माहेश्वरः शिरोभागे भवो भाले सदावतु। भ्रुवोर्मध्ये महातेजास् त्रिनेत्रो नेत्रयोर्द्वयोः पिनाकी नासिकादेशे कर्णयोर्गिरिजापतिः। उग्रः कपोलतो रक्षेन् मुखदेशे महाभुजः। जिह्वायामन्धकध्वंसी दन्तान् रक्षतु मृत्युजित्। नीलकण्ठः सदा कण्ठे पृष्ठे कामाङ्गनासनः। त्रिपुरारिः स्कन्धदेशे बाहवोश्च चन्द्रशेखरः। हस्तिचर्मधरो हस्ते नखाङ्गुलिषु शूलभृत्। भवानी सह पातु हृदयं पातु दरकटिर्मृडः। गुदे लिङ्गे च मेढ्रे च नाभौ च प्रमथाधिपः। जङ्घोरुचरणे भीमः सर्वाङ्गे केशवप्रियः। रोमकूपे विरूपाक्षः शब्दे स्पर्शे च योगविक्। रक्तमज्जावसामास शुक्रे वसुगणार्चितः। प्राणापानसमानेषु दानव्यानेषु धूर्जटिः। रक्षाहीनं तु यतस्थानं वर्जितं कवचेन यत्। तत्सर्वं रक्ष मे देवा व्याधिर्दुर्गज्वरादितः। कार्यं कर्म त्विदं प्राज्ञैर्दीपं प्रज्वाल्य सर्पिषा। निवेद्य शिखिनेत्राय वारयेच्चोत्तरं मुखं। ज्वरदाह परिक्रान्तं तथान्यव्याधिसंयुतं। कुशैः सम्मार्ज्य सम्मार्ज्य क्षिप्येदीप्सिखे ज्वरम्। ऐकाहिकं द्व्याहिकं वा तृतीयकचतुर्थकं वातपित्तकफोद्भूतं सन्निपातोग्रतेजसम्। अन्यद्दुःखदुराधर्षं कर्म चाभिचारिकं। धातुस्थं कफसम्मिश्रं विषमकामसम्भवं। भूताभिसङ्गसङ्गर्तं भूतचेष्टादिसंस्थितं। शिवाज्ञां घोरमन्त्रेण पूर्ववृत्तं स्वयं स्मर। जहि देहं मनुष्यस्थ दीपं गच्छ महाज्वर। कृत्वा तु कवचं दिव्यं सर्वव्याधिभयार्दनं। न बाधन्ते व्याधयस्तं बालग्रहभयाश्च ये। लूताविस्फोटकं घोर शिरोर्तिक्षर्दिविग्रहं। कामलाक्षयकासञ्च गुल्मस्मरीभगन्धरान्। शूलोन्मादञ्च हृद्रोगं यकृतं पाण्डुविद्रधिम्। अतिसारादयो रोगा डाकनिग्रहपीडितां। पामा विचर्चिकाद्रु कुष्ठव्याधिविसार्दनं। स्मरणान्नाशयत्यासु कवचं शूलपाणिनः। यस्तु स्मरति नित्यं वै यस्तु धारयते नरः। समुक्तः सर्वपापेभ्यो वसेच्छिवपुरे चिरं। शक्यव्रतस्य दानस्य यज्ञस्यास्तीव शास्त्रतः। न संख्या विद्यते शम्भोः सर्वकामफलप्रदं। श्रोतव्यं सततं भक्त्या कवचं सर्वकामिकं। लिखितं तिष्ठते यस्य गृहे सम्यगनुत्तमं। न तत्र कलहोद्वेगं न कालमरणं भवेत्। नाल्पप्रजाः स्त्रियस्तत्र न दौर्भाग्यसमाश्रिताः। तस्मान्माहेश्वरं नाम कवचं सुरगणार्चितं। श्रोतव्यं पठितव्यं च मन्तव्यं भावुकप्रदं। माहेश्वरस्य कवचं सर्वव्याधिनिषूदनं। यः पठेच्चेन्नरो नित्यं स व्रजेच्छाङ्करं पुरम्। ॐ नमो भगवते रुद्राय। राजोवाच। अङ्गन्यासं यदुक्तं भो महेशाक्षरसंयुतं। विधानं कीदृशं तस्य कर्तव्यं केन हेतुना। तद्वदस्व महाभाग विस्तरेण ममाग्रतः। भृगुरुवाच। कवचं माहेश्वरं राजन् देवैरपि सुदुर्लभं। यः करोति स्वगात्रेषु पूतात्मा सम्भवेन्नरः। कृत्वा न्यासमिमं यस्तु सङ्ग्रामप्रविशेन्नरः। न सरास्तोमरास्तस्य खड्गशक्तिपरस्वधाः। प्रभवन्ति रिपोः क्वापि भवेच्छिवपराक्रमः। व्याधिग्रस्तस्तु यः कश्चित् कारयेच्चैव मार्जनम्। एकादशकुशैः साग्रैर्मुक्तो भवति नान्यथा। न भूता न पिशाचाश्च कूष्माण्डा न विनायकाः। शिवस्मरणमात्रेण न विसन्ति कलेवरे। ॐ नमः पञ्चवक्त्राय शशिसोमार्कनेत्राय भयार्तानामभयाय मम सर्वगात्ररक्षार्थे विनियोगः। ॐ ह्रौं ह्रां ह्रं मन्त्रेणानेन वृषगोमयभस्मस्नानम् आमन्त्र्य ललाटे तिलकमादाय पठेत्। त्राहि मां देव दुष्प्रेक्ष्य शत्रूणां भयवर्धन। ॐ स्वच्छन्दभैरवः प्राच्याम् आग्नेयां शिखिलोचनः। भूतेशो दक्षिणे भागे नैऋत्यां भीमदर्शनः। वारुणे वृषकेतुश्च वायौ रक्षतु शङ्करः। दिग्वासाः सौम्यतो नित्य मैशान्यां मदनान्तकः। वामदेव ऊर्ध्वतो रक्षेत् अधो रक्षेत् त्रिलोचनः। पुरारिः पुरतः पातु कपर्दी पातु पृष्ठतः। विश्वेशो दक्षिणे भागे वामे कालीपतिः सदा। माहेश्वरः शिरोभागे भवो भाले सदावतु। भ्रुवोर्मध्ये महातेजास् त्रिनेत्रो नेत्रयोर्द्वयोः। पिनाकी नासिकादेशे कर्णयोर्गिरिजापतिः। उग्रः कपोलतो रक्षेन् मुखदेशे महाभुजः। जिह्वायामन्धकध्वंसी दन्तान् रक्षतु मृत्युजित्। नीलकण्ठः सदा कण्ठे। पृष्ठे कामाङ्गनासनः। त्रिपुरारिः स्कन्धदेशे बाहवोश्च चन्द्रशेखरः। हस्तिचर्मधरो हस्ते नखाङ्गुलिषु शूलभृत्। भवानी सह पातु हृदयं पातु दरकटिर्मृडः। गुदे लिङ्गे च मेढ्रे च नाभौ च प्रमथाधिपः। जङ्घोरुचरणे भीमः सर्वाङ्गे केशवप्रियः। रोमकूपे विरूपाक्षः शब्दे स्पर्शे च योगविक्। रक्तमज्जावसामास शुक्रे वसुगणार्चितः। प्राणापानसमानेषु दानव्यानेषु धूर्जटिः। रक्षाहीनं तु यतस्थानं वर्जितं कवचेन यत्। तत्सर्वं रक्ष मे देवा व्याधिर्दुर्गज्वरादितः। कार्यं कर्म त्विदं प्राज्ञैर्दीपं प्रज्वाल्य सर्पिषा। निवेद्य शिखिनेत्राय वारयेच्चोत्तरं मुखं। ज्वरदाह परिक्रान्तं तथान्यव्याधिसंयुतं। कुशैः सम्मार्ज्य सम्मार्ज्य क्षिप्येदीप्सिखे ज्वरम्। ऐकाहिकं द्व्याहिकं वा तृतीयकचतुर्थकं। वातपित्तकफोद्भूतं सन्निपातोग्रतेजसम्। अन्यद्दुःखदुराधर्षं कर्म चाभिचारिकं। धातुस्थं कफसम्मिश्रं विषमकामसम्भवं। भूताभिसङ्गसङ्गर्तं भूतचेष्टादिसंस्थितं। शिवाज्ञां घोरमन्त्रेण पूर्ववृत्तं स्वयं स्मर। जहि देहं मनुष्यस्थ दीपं गच्छ महाज्वर। कृत्वा तु कवचं दिव्यं सर्वव्याधिभयार्दनं। न बाधन्ते व्याधयस्तं बालग्रहभयाश्च ये। लूताविस्फोटकं घोर शिरोर्तिक्षर्दिविग्रहं। कामलाक्षयकासञ्च गुल्मस्मरीभगन्धरान्। शूलोन्मादञ्च हृद्रोगं यकृतं पाण्डुविद्रधिं। अतिसारादयो रोगा डाकनिग्रहपीडितां। पामाविचर्चिकाद्रु कुष्ठव्याधिविसार्दनं। स्मरणान्नाशयत्यासु कवचं शूलपाणिनः। यस्तु स्मरति नित्यं वै यस्तु धारयते नरः। समुक्तः सर्वपापेभ्यो वसेच्छिवपुरे चिरं। शक्यव्रतस्य दानस्य यज्ञस्यास्तीव शास्त्रतः। न संख्या विद्यते शम्भोः सर्वकामफलप्रदं। श्रोतव्यं सततं भक्त्या कवचं सर्वकामिकं। लिखितं तिष्ठते यस्य गृहे सम्यगनुत्तमं। न तत्र कलहोद्वेगं नाकालमरणं भवेत्। नाल्पप्रजाः स्त्रियस्तत्र न दौर्भाग्यसमाश्रिताः। तस्मान्माहेश्वरं नाम कवचं सुरगणार्चितं। श्रोतव्यं पठितव्यं च मन्तव्यं भावुकप्रदं। माहेश्वरस्य कवचं सर्वव्याधिनिषूदनं। यः पठेच्चेन्नरो नित्यं स व्रजेच्छाङ्करं पुरम्। ॐ नमो भगवते रुद्राय। राजोवाच। अङ्गन्यासं यदुक्तं भो महेशाक्षरसंयुतं। विधानं कीदृशं तस्य कर्तव्यं केन हेतुना तद्वदस्व महाभाग विस्तरेण ममाग्रतः। भृगुरुवाच कवचं माहेश्वरं राजन् देवैरपि सुदुर्लभं यः करोति स्वगात्रेषु पूतात्मा सम्भवेन्नरः। कृत्वा न्यासमिमं यस्तु संग्रामप्रविशेन्नरः न सरास्तो मरास्तस्य खड्गशक्तिपरस्वधाः प्रभवन्ति रिपोह क्वापि भवेच्छिवपराक्रमः। व्याधिग्रस्तस्तु यः कश्चित् कारयेच्चैव मार्जनम् एकादशकुशैः साग्रैर्मुक्तो भवति नान्यथा। न भूता न पिशाचाश्च कूष्माण्डा न विनायकाः शिवस्मरणमात्रेण न विसन्ति कलेवरे। ॐ नमः पञ्चवक्त्राय शशिसोमार्कनेत्राय भयार्तानामभयाय मम सर्वगात्ररक्षार्थे विनियोगः। ॐ ह्रौं ह्रां ह्रं मन्त्रेणानेन वृषगोमयभस्मस्नानम् आमन्त्र्य ललाटे तिलकमादाय पठेत्। त्राहि मां देव दुष्प्रेक्ष्य शत्रूणां भयवर्धन। ॐ स्वच्छन्दभैरवः प्राच्याम् आग्नेयां शिखिलोचनः भूतेशो दक्षिणे भागे नैऋत्यां भीमदर्शनः वारुणे वृषकेतुश्च वायौ रक्षतु शङ्करः। दिग्वासाः सौम्यतो नित्य मैशान्यां मदनान्तकः। वामदेव ऊर्ध्वतो रक्षेत् अधो रक्षेत् त्रिलोचनः। पुरारिः पुरतः पातु कपर्दी पातु पृष्ठतः। विश्वेशो दक्षिणे भागे वामे कालीपतिः सदा। माहेश्वरः शिरोभागे भवो भाले सदावतु। भ्रुवोर्मध्ये महातेजास् त्रिनेत्रो नेत्रयोर्द्वयोः पिनाकी नासिकादेशे कर्णयोर्गिरिजापतिः। उग्रः कपोलतो रक्षेन् मुखदेशे महाभुजः। जिह्वायामन्धकध्वंसी दन्तान् रक्षतु मृत्युजित्। नीलकण्ठः सदा कण्ठे पृष्ठे कामाङ्गनासनः। त्रिपुरारिः स्कन्धदेशे बाहवोश्च चन्द्रशेखरः। हस्तिचर्मधरो हस्ते नखाङ्गुलिषु शूलभृत्। भवानी सह पातु हृदयं पातु दरकटिर्मृडः। गुदे लिङ्गे च मेढ्रे च नाभौ च प्रमथाधिपः। जङ्घोरुचरणे भीमः सर्वाङ्गे केशवप्रियः। रोमकूपे विरूपाक्षः शब्दे स्पर्शे च योगविक्। रक्तमज्जावसामास शुक्रे वसुगणार्चितः। प्राणापानसमानेषु दानव्यानेषु धूर्जटिः। रक्षाहीनं तु यतस्थानं वर्जितं कवचेन यत्। तत्सर्वं रक्ष मे देवा व्याधिर्दुर्गज्वरादितः। कार्यं कर्म त्विदं प्राज्ञैर्दीपं प्रज्वाल्य सर्पिषा। निवेद्य शिखिनेत्राय वारयेच्चोत्तरं मुखं। ज्वरदाह परिक्रान्तं तथान्यव्याधिसंयुतं। कुशैः सम्मार्ज्य सम्मार्ज्य क्षिप्येदीप्सिखे ज्वरम्। ऐकाहिकं द्व्याहिकं वा तृतीयकचतुर्थकं वातपित्तकफोद्भूतं सन्निपातोग्रतेजसम् अन्यद्दुःखदुराधर्षं कर्म चाभिचारिकं धातुस्थं कफसम्मिश्रं विषमकामसम्भवं भूताभिसङ्गसङ्गर्तं भूतचेष्टादिसंस्थितं शिवाज्ञां घोरमन्त्रेण पूर्ववृत्तं स्वयं स्मर। जहि देहं मनुष्यस्थ दीपं गच्छ महाज्वर कृत्वा तु कवचं दिव्यं सर्वव्याधिभयार्दनं न बाधन्ते व्याधयस्तं बालग्रहभयाश्च ये। लूताविस्फोटकं घोर शिरोर्तिक्षर्दिविग्रहं कामलाक्षयकासञ्च गुल्मस्मरीभगन्धरान् शूलोन्मादञ्च हृद्रोगं यकृतं पाण्डुविद्रधिम् अतिसारादयो रोगा डाकनिग्रहपीडितां पामाविचर्चिकाद्रु कुष्ठव्याधिविसार्दनं स्मरणान्नाशयत्यासु कवचं शूलपाणिनः। यस्तु स्मरति नित्यं वै यस्तु धारयते नरः समुक्तः सर्वपापेभ्यो वसेच्छिवपुरे चिरं। शक्यव्रतस्य दानस्य यज्ञस्यास्तीव शास्त्रतः न संख्या विद्यते शम्भोः सर्वकामफलप्रदं। श्रोतव्यं सततं भक्त्या कवचं सर्वकामिकं लिखितं तिष्ठते यस्य गृहे सम्यगनुत्तमं। न तत्र कलहोद्वेगं नाकालमरणं भवेत् नाल्पप्रजाः स्त्रियस्तत्र न दौर्भाग्यसमाश्रिताः। तस्मान्माहेश्वरं नाम कवचं सुरगणार्चितं श्रोतव्यं पठितव्यं च मन्तव्यं भावुकप्रदं। माहेश्वरस्य कवचं सर्वव्याधिनिषूदनं यः पठेच्चेन्नरो नित्यं स व्रजेच्छाङ्करं पुरम्। ॐ नमो भगवते रुद्राय। राजोवाच अङ्गन्यासं यदुक्तं भो महेशाक्षरसंयुतं विधानं कीदृशं तस्य कर्तव्यं केन हेतुना तद्वदस्व महाभाग विस्तरेण ममाग्रतः। भृगुरुवाच कवचं माहेश्वरं राजन् देवैरपि सुदुर्लभं यः करोति स्वगात्रेषु पूतात्मा सम्भवेन्नरः। कृत्वा न्यासमिमं यस्तु सङ्ग्रामप्रविशेन्नरः न सरास्तो मरास्तस्य खड्गशक्तिपरस्वधाः। प्रभवन्ति रिपोह क्वापि भवेच्छिवपराक्रमः। व्याधिग्रस्तस्तु यः कश्चित् कारयेच्चैव मार्जनम् एकादशकुशैः साग्रैर्मुक्तो भवति नान्यथा। न भूता न पिशाचाश्च कूष्माण्डा न विनायकाः शिवस्मरणमात्रेण न विसन्ति कलेवरे। ॐ नमः पञ्चवक्त्राय शशिसोमार्कनेत्राय भयार्तानामभयाय मम सर्वगात्ररक्षार्थे विनियोगः। ॐ ह्रौं ह्रां ह्रं मन्त्रेणानेन वृषगोमयभस्मस्नानम् आमन्त्र्य ललाटे तिलकमादाय पठेत्। त्राहि मां देव दुष्प्रेक्ष्य शत्रूणां भयवर्धन। ॐ स्वच्छन्दभैरवः प्राच्याम् आग्नेयां शिखिलोचनः। भूतेशो दक्षिणे भागे नैऋत्यां भीमदर्शनः। वारुणे वृषकेतुश्च वायौ रक्षतु शङ्करः। दिग्वासाः सौम्यतो नित्य मैशान्यां मदनान्तकः। वामदेव ऊर्ध्वतो रक्षेत् अधो रक्षेत् त्रिलोचनः। पुरारिः पुरतः पातु कपर्दी पातु पृष्ठतः। विश्वेशो दक्षिणे भागे वामे कालीपतिः सदा। माहेश्वरः शिरोभागे भवो भाले सदावतु। भ्रुवोर्मध्ये महातेजास् त्रिनेत्रो नेत्रयोर्द्वयोः। पिनाकी नासिकादेशे कर्णयोर्गिरिजापतिः। उग्रः कपोलतो रक्षेन् मुखदेशे महाभुजः। जिह्वायामन्धकध्वंसी दन्तान् रक्षतु मृत्युजित्। नीलकण्ठः सदा कण्ठे पृष्ठे कामाङ्गनासनः। त्रिपुरारिः स्कन्धदेशे बाहवोश्च चन्द्रशेखरः। हस्तिचर्मधरो हस्ते नखाङ्गुलिषु शूलभृत्। भवानी सह पातु हृदयं पातु दरकटिर्मृडः। गुदे लिङ्गे च मेढ्रे च नाभौ च प्रमथाधिपः। जङ्घोरुचरणे भीमः सर्वाङ्गे केशवप्रियः। रोमकूपे विरूपाक्षः शब्दे स्पर्शे च योगविक्। रक्तमज्जावसामास शुक्रे वसुगणार्चितः। प्राणापानसमानेषु दानव्यानेषु धूर्जटिः। रक्षाहीनं तु यतस्थानं वर्जितं कवचेन यत्। तत्सर्वं रक्ष मे देवा व्याधिर्दुर्गज्वरादितः। कार्यं कर्म त्विदं प्राज्ञैर्दीपं प्रज्वाल्य सर्पिषा। निवेद्य शिखिनेत्राय वारयेच्चोत्तरं मुखं। ज्वरदाह परिक्रान्तं तथान्यव्याधिसंयुतं। कुशैः सम्मार्ज्य सम्मार्ज्य क्षिप्येदीप्सिखे ज्वरम्। ऐकाहिकं द्व्याहिकं वा तृतीयकचतुर्थकं। वातपित्तकफोद्भूतं सन्निपातोग्रतेजसं। अन्यद्दुःखदुराधर्षं कर्म चाभिचारिकं। धातुस्थं कफसम्मिश्रं विषमकामसम्भवं। भूताभिसङ्गसङ्गर्तं भूतचेष्टादिसंस्थितं। शिवाज्ञां घोरमन्त्रेण पूर्ववृत्तं स्वयं स्मर। जहि देहं मनुष्यस्थ दीपं गच्छ महाज्वर। कृत्वा तु कवचं दिव्यं सर्वव्याधिभयार्दनं। न बाधन्ते व्याधयस्तं बालग्रहभयाश्च ये। लूताविस्फोटकं घोर शिरोर्तिक्षर्दिविग्रहं। कामलाक्षयकासञ्च गुल्मस्मरीभगन्धरान्। शूलोन्मादञ्च हृद्रोगं यकृतं पाण्डुविद्रधिम्। अतिसारादयो रोगा डाकनिग्रहपीडितां। पामाविचर्चिकाद्रु कुष्ठव्याधिविसार्दनं। स्मरणान्नाशयत्यासु कवचं शूलपाणिनः। यस्तु स्मरति नित्यं वै यस्तु धारयते नरः। समुक्तः सर्वपापेभ्यो। वसेच्छिवपुरे चिरं। शक्यव्रतस्य दानस्य यज्ञस्यास्तीव शास्त्रतः। न संख्या विद्यते शम्भोः सर्वकामफलप्रदं। श्रोतव्यं सततं भक्त्या कवचं सर्वकामिकं। लिखितं तिष्ठते यस्य गृहे सम्यगनुत्तमं। न तत्र कलहोद्वेगं न कालमरणं भवेत्। नाल्पप्रजाः स्त्रियस्तत्र न दौर्भाग्यसमाश्रिताः। तस्मान्माहेश्वरं नाम कवचं सुरगणार्चितं। श्रोतव्यं पठितव्यं च मन्तव्यं भावुकप्रदं। माहेश्वरस्य कवचं सर्वव्याधिनिषूदनं। यः पठेच्चेन्नरो नित्यं स व्रजेच्छाङ्करं पुरं। श्रीमाहेश्वरकवचं सम्पूर्णम्।